युगादिकृद्युगावर्तो युगादिकृद्युगावर्तो नैकमायो महाशनः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टश् इष्टो विशिष्टशिष्टेष्टश् शिखण्डी नहुषो वृषः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः विश्वबाहुर्महीधरः इष्टो विशिष्टशिष्टेष्टश् शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः अप्रमत्तः प्रतिष्ठितः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टश् शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः।